सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अनुल्लङ्घ्याः न्यायनियमाः। न्यायाधीशः न्यायपीठे उपविश्य वादिप्रतिवादिनोः कथनं शृण्वन् आसीत्। तावता युवराजः क्रोधम् उद्ववमन् तत्र आगतः। न्यायाधीशः शान्तमुद्रया मन्दहासं प्रकटयन् युवराजस्य मुखम् अपश्यत्। मम सहचरः भवता कारागारे स्थापितः इति श्रुतं। किम् एतत्? विमुच्यतां सः, युवराजः क्रोधेन अवदत्। अपराधं विचार्य साक्ष्यादिकं परिशील्य सः सप्ताहात्मकेन कारागारवासेन मया दण्डितः। यथापराधं दण्डः प्राप्येत सर्वेण अपि, न्यायाधीशः गाम्भीर्येण अवदत्। सः अस्ति मम सहचरः, सः विमोक्तव्यः एव, सानुरोधम् आज्ञास्वरेण अवदत् युवराजः। युक्तायुक्तां विचार्य दण्डनं विहितं न्यायपीठेन। विहितस्य दण्डस्य अपाकरणे अधिकारः तु महाराजस्य एव। अतः एतद्विषये महाराजः एव प्रार्थनीयः। न्यायपीठेन न किमपि कर्तुं शक्यम् इति अवदत् न्यायाधीशः। एतस्य अल्पस्य विषयस्य निमित्तं महाराजः किमर्थं प्रार्थ्येत? अहं भावीराजा, युवराजः आदिशामि, सः मुच्यताम्। भाविनीराजनि तत्र भवती आदरं प्रदर्शयन् अहं प्रार्थये। इदानीं विचारणा काचित् प्रचलति, तत्र विघ्नकरणं न शोभते। कृपया इतः बहिः गम्यताम्। न्यायपीठस्य निर्णयः सम्मतः यदि न स्यात् तर्हि महाराजः निवेद्यताम्। किं युवराजं माम् एव भवान् वदति बहिः गम्यताम् इति? वेतनभोगिनः कियत् दार्ष्ट्यं तव? युवराजवर्य, न्यायपीठस्य अगौरवं न करणीयम्। न्यायपीठेन राजपीठे आदरः दर्श्यते, तथैव राजपीठेन अपि न्यायपीठे आदरः दर्शनीयः। युवराजम् उद्दिश्य निर्गच्छ इति कथनं किम् आदरदर्शनस्य चिह्नं? युवराजः महता क्रोधेन अपृच्छत्। युवराजवर्य, न्यायालये एतादृशस्य अविनयस्य प्रदर्शनं न शोभते। तत्रापि भावीराजा प्रजानां पुरतः आदर्शस्य उपस्थापयिता एवं कदापि न कुर्यात्। न्यायालयकार्ये विघ्नः कृतः, औद्धत्यं च दर्शितम् इत्यतः दिनात्मकेन कारागारवासेन भवान् दण्ड्यते एतेन न्यायपीठेन इति दृढस्वरेण अवदत् न्यायाधीशः। एतस्य श्रवणात् सर्वे स्तब्धाः अभवन्। न्यायाधीशस्य आज्ञां पुरस्कृत्य भटाः युवराजं कारागारं प्रति अनयन्। एतावता स्वस्य सापराधतां ज्ञातवान् युवराजः विना विरोधं कारागारं प्रति अगच्छत्। महाराजेन एषा वार्ता श्रुता। यस्मिन् राज्ये एतादृशाः निर्भीकाः न्यायैकपक्षपातिनः भवेयुः तस्मिन् राज्ये प्रजाः सुखेन तिष्ठन्ति इत्यत्र सन्देहः एव नास्ति। न्यायनियमानाम् उल्लङ्घनं केनापि कर्तुं न शक्यते इति अवदत् सः।